नमस्कारः शुभमध्याह्नः आरोग्यं सम्यक् अस्ति सर्वेषां अस्तु पठामः वा श्लोकं वदामः वा सम्यक् उपविशन्तु प्रार्थनां कुर्मः सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वंदे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वंदे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वंदे संस्कृतमातरं कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतम् समीचीनम् एकवारं ऋतूनां नामानि वदामि वसन्त ऋतुः ग्रीष्म ऋतुः वर्षा ऋतुः शरद् ऋतुः हेमन्त ऋतुः शिशिर ऋतुः मासानां नामानि चैत्रः वैशाखः ज्येष्ठः आषाढः श्रावणः भाद्रपदः आश्वयुजः कार्तिकः मार्गशीर्षः पुष्यः माघः फाल्गुनः राशिनां नामानि मेषः वृषभः मिथुनः कर्कटकः सिंहः कन्या तुला वृश्चिकः धनुः मकरः कुम्भः मीनः तिथिनां नामानि वदामः प्रतिपत् द्वितीया दण्डदीपः उत्तमम् उत्तमं मम उपरि दण्डदीपः अस्ति समीचीनं पुस्तकम् अस्ति लेखनी अस्ति लेखनी कुत्र अस्ति पुस्तकस्य उपरि लेखनी अस्ति पुस्तकस्य उपरि पुस्तकस्य उपरि लेखनी अस्ति उपनेत्रम् अस्ति कुत्र अस्ति उपनेत्रम् पुस्तकम् अस्ति उपनेत्रम् अस्ति पुस्तकस्य उपरि उपनेत्रम् अस्ति पुस्तकस्य उपरि उपनेत्रम् अस्ति पुस्तकस्य उपरि उपनेत्रम् अस्ति सङ्गणकं कुत्र अस्ति सङ्गणकं कुत्र अस्ति उत्पीठिकायाः उत्पीठिकायाः उपरि सङ्गणकम् अस्ति उदग्रयानं कुत्र अस्ति कस्य उपरि उदग्रयानम् अस्ति गृहस्य उपरि उदग्रयानम् अस्ति गृहस्य उपरि उदग्रयानम् अस्ति इदानीं वदतु उपरि किं किम् अस्ति उपरि वदतु श्रिया पुस्तकस्य उपरि मम नाम आरुषि महता अद्य अहं मार्जाला रे मार्जाला गायामि मार्जाला रे मार्जाला कुत्र गतोऽस्मि त्वम् अत्रैवस्मि आगतोऽस्मि राजगृहात् एवम् मार्जाला रे मार्जाला कुत्र गतोऽस्मि त्वम् अत्रैवास्मि आगतोऽस्मि राजगृहात् एवम् जालाये मार्जाला किं दृष्टं तत्र तावदीग्रहमूषकपुत्रः न हि दृष्ट्यो नत्र मार्जाला रे मार्जाला किं दृष्टं तत्र तावदीग्रहमूषकपुत्रः न हि दृष्ट्यो नत्र नमस्ते मम नाम संवितः अद्य अहं कथा वदामि काकः जलं पातुम् इच्छति
युवकः जलस्य कृते अत्र तत्र सर्वत्र गच्छति। काकः नद्यां पश्यति जलं नास्ति। काकः कूपे पश्यति जलं नास्ति। ग्रीष्म ऋतुः अतः कुत्र अपि जलं नास्ति। वृक्षस्य पृष्ठतः एकः गटः अस्ति। गटे जलम् अपि अस्ति। काकः गटस्य उपरि उपविशति। काकः जलं पातुं न। नमस्ते, मम नाम कार्तिकः। अहम् उत्तर अमेरिका देशे कैलिफोर्निया राष्ट्रे सैन होजे नगरे अस्मि। अहम् राष्ट्रीय संस्कृत विश्वविद्यालयस्य अंतर्जाल पाठ्यक्रमं बालगोकुलं छात्रा अस्मि। अहम् अद्य श्लोकमयि वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। नमस्ते, मम नाम साहिती रायप्रो। अहम् बालगोकुलं मध्ये संस्कृतं पठामि। अहम् अमेरिका देशे सान् होजे नगरे अस्मि। अहम् एकं श्लोकं वदामि, एकं गीतं गायामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। जन्मदिनमिदम् ऐ प्रिय सखी, शन्तनोतु ते सर्वदा मुदम्। जन्मदिनमिदम् ऐ प्रिय सखी, शन्तनोतु ते सर्वदा मुदम्। प्रार्थयामहे भवशतायुषी, प्रार्थयामहे भवशतायुषी। ईश्वर सता त्वां रक्षतु, ईश्वर सता त्वां रक्षतु। पुण्यकर्मणा कीर्तिमर्जय, पुण्यकर्मणा कीर्तिमर्जय। जीवनं तवा भवतु सार्थकम्, जीवनं तवा भवतु सार्थकम्, भवतु सार्थकम्, भवतु सार्थकम्, भवतु सार्थकम्। धन्यवाद। जन्मदिनमिदम् ऐ प्रिय सखे, शन्तनोनुते सर्वदा मुदम्। नमस्ते, मम नाम आशिका वेङ्कटेश। अहं बेङ्गलूरु नगरे वसामि। अद्य अहं श्लोकानि एकाष्टकं वाक्यानि च वदामि। श्लोकानि: सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, नित्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः, गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरुरेव गतिः, गुरुमेव भजे, गुरुरैव सहास्मि। नमो गुरवे। न गुरोः परमम् इषुरस्मि गुरोः, अतरस्ति गुरो, मम पाहि गुरो। श्रीगुरुभ्यो नमः। मम नाम स्वस्तिकः। अहं चतुर्थकक्षायां पठामि। मम शालायाः नाम मैग्नोलिया मारुति पब्लिक् स्कूल् इति। हरि ओम्, नमस्कारः। मम परिवारः, मम गृहे मम जननी, जनकः, अनुजा, अहं च वसामः। मम जनन्याः नाम अन्नपूर्णा इति। सा गृहिणी।
सा सर्वदा सुगुणान् पाठयति भोजनं करिष्यति गीतां कथां सर्वं पाठयति अहं मम अम्बां बहु स्निह्यामि मम जनकः मम जनकस्य नाम सूर्यनारायणः इति नमस्ते मम नाम एल्मोविया अहं सप्तवर्षीयः अस्मि अहं द्विकक्षः पठामि अद्य सोमवासरे इदानीं समयः सार्धपञ्चवादने इदानीम् अहं श्लोकः वदामि भवते वसति लक्ष्मीः तव मध्ये सवेस्वती तव मूले स्थिता गौरी भवाते कवदसनम् कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा तन्मपक्वविशालाक्षि मन्मकेशविरन्निनी नित्यं पद्मालयां देवी नामं पातु सरस्वती पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं नित्यं वन्दे संस्कृतमातरम् नमस्कारः इदानीम् अहं वाक्यानि वदामि सः बालकः बालकस्य स्यूतः अत्र अस्ति बालकस्य द्विचक्रिकायाः उपरि बालकः गच्छति सः बालकः बालकः गायति बालकस्य युतकं केसरवर्णं बालकः धावति